अभिवादे अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी ऐषमः भारत मोबिलिटी ग्लोबल एक्सपो इत्येतस्य कुर्यात् उद्घाटनम्। दिल्ल्यां राष्ट्रिय राजधानी क्षेत्रे च 3 स्थानेषु आयोज्यमानमस्ति एशिया महाद्वीपस्य सर्वतः बृहन् वाहन प्रदर्शनक्रमः। राष्ट्रपति पदासीना द्रौपदी मुर्मुः उत्कृष्टेभ्यः क्रीडकेभ्यः अद्य प्रदद्यात् राष्ट्रीय खेल पुरस्कारान्। डी गुकेशः, मनु भाकरः, हरमनप्रीत सिंहः, प्रवीण कुमारः च प्राप्नुयुः मेजर ध्यानचंद खेल रत्न पुरस्कारान्। दिल्ली विधानसभा निर्वाचनमालक्ष्य नामाङ्कन दिवसावसानमद्य। साम्प्रतं यावत् 70 55,500 संख्याकाः प्रत्याशिनः विहितवन्तः। साम्प्रतं यावत् नामाङ्कनं फेब्रुवरी मासस्य 5मे दिनाङ्के भवेत् तावत् नवदिल्ल्यां मतदानम्। गाजा क्षेत्रे संघर्ष विराम स्वीकरणात् परम् इस्राएलदेशस्य मन्त्रिमण्डलस्य उपवेशने जायमानः विलम्बः। संयुक्तराज्य अमेरिकीयः विदेशमन्त्री उक्तवान् यत् रविवासरात् प्रभृति अनुपालितः भवेत् संघर्ष विरामावधिपरः सन्धिः। अथ क्रीडावार्तासु। इंडिया ओपन बैडमिंटन इत्याख्य प्रतियोगितायां पीवी सिन्धु किरण जॉर्ज इत्येतयोः प्रागुपान्त्यचक्रीया स्पर्धाद्य। सात्विक चिराग युगलमपि क्रीडेत् अद्य प्रागुपान्त्यचक्रीयां स्पर्धाम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी ऐषमः भारत मोबिलिटी ग्लोबल एक्सपो इत्येतस्य द्वितीयं संस्करणम् अद्य उद्घाटयेत्। अद्य प्रभृति समारभ्यमाणः एषः वाहन प्रदर्शनपरः कार्यक्रमः जनवरी मासस्य 22 दिनाङ्कं यावत् आयोजितः स्यात्। एतत् आयोजनं वाहनोद्योगक्षेत्रे क्रान्तिकारी पदक्षेपत्वेन कथ्यमानमस्ति यत् समग्रमूल्यादिप्रकरणम् आधृत्य भविष्ये वाहनादिसम्बद्धानां समाधानानाम् अनेकानि द्वाराणि उद्घाटयिष्यति। ऐषमः आयोजनस्य विषयः अस्ति बियॉन्ड बाउण्ड्रीज अर्थात् सीमापारमिति। कार्यक्रमः एषः नवदिल्ल्याः प्रगतिमैदानस्थिते भारतमण्डपम् इत्यत्र द्वारकास्थितायां यशोभूमौ अथ ग्रेटर नोएडा क्षेत्रस्य इंडिया एक्सपो सेंटर एंड मार्ट इत्येतस्मिन् च प्रदर्शनकेन्द्रे आयोजितः अस्ति। नवाधिकसंख्याकैः प्रदर्शनकार्यक्रमैः अथ च 5 लक्षलोकैः सह एषः प्रदर्शनक्रमः वाहनक्षेत्रीय समाधानानां पूर्णां श्रृङ्खलां प्रदर्शयिष्यति। अन्ताराष्ट्रीय सहभागिता ऐषमः सर्वाधिकी अस्ति यतः 100,500 संख्याकाः वाहनविज्ञाः एतत् क्षेत्रीयं भविष्यं निर्धारयितुम् अत्र समवेताः सन्ति। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य ऐषमः राष्ट्रीय खेल पुरस्कारान् प्रदद्यात्। राष्ट्रपति भवने आयोज्यमाने समारोहे शत्रुञ्जय क्रीडायां विश्वविजेता डी गुकेशः, पेरिस ओलम्पिक क्रीडासु पदकद्वयम् अर्जयित्री मनु भाकर इत्येषा, भारतीय हॉकी दलस्य नायकः हरमनप्रीत सिंहः अथ पेरिस पैरालम्पिक प्रतियोगितायां स्वर्णपदक विजेता प्रवीण कुमारः च मेजर ध्यानचंद खेल रत्न पुरस्कारेण सम्मानिताः भवेयुः। एतदतिरिच्य 34 क्रीडकाः अर्जुन पुरस्कारान् अपि अवाप्नुयुः। सिंगापुरदेशस्य राष्ट्रपतिः थर्मन षण्मुग रत्नम् इत्येषः 5 दिवसीय भारतयात्रायामस्ति। राष्ट्रपतिपदासीनां द्रौपदी मुर्मू इत्येताम् अथ प्रधानमन्त्रिणं नरेन्द्र मोदिनं सम्मिल्य सिंगापुर राष्ट्रपतिः पत्रकारवार्ताम् अकरोत्। असौ उक्तवान् यत् 65-19 वर्षे सिंगापुरदेशस्य स्वतन्त्रताम् अङ्गीकर्तुं प्रथमदेशेषु भारतदेशः अन्यतमः आसीत्। तदा प्रभृति भारत सिंगापुरदेशयोः सम्बन्धाः सुदृढाः जाताः। सिंगापुरदेशः अनेकवर्षेभ्यः भारते निवेशकर्तृषु देशेषु सर्वथा प्रथमक्रमे अस्ति। देशयोः च परस्परसम्बन्धाः व्यापकरणनीतिकसहभागितारूपेण नवीनीकृताः। यदीयां च घोषणां विगतवर्षस्य सेप्टेम्बर् मासे प्रधानमन्त्री नरेन्द्र मोदी सिंगापुर यात्राक्रमे कृतवान्।
राष्ट्रपति पदासीना द्रौपदी मुर्मुः सिंगापुर राष्ट्रपतेः थर्मन षण्मुगरत्नम् इत्यस्य सम्मानने राष्ट्रपतिभवने भोजस्य आयोजनम् अकरोत्। राष्ट्रपतेः अथ तदीय प्रतिनिधिमण्डलस्य राष्ट्रपतिभवने स्वागतं कुर्वती राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अवदत् यत् उभयोः देशयोः मिथः सम्बन्धाः एतेषु दिनेषु प्रगाढतां यान्ति इति। साझा इतिहास, विश्वास और पारस्परिक सम्मान पर आधारित मैत्री की लंबे परंपरा तथा विभिन्न क्षेत्रों में व्यापक सहयोग के कारण भारत सिंगापुर सहयोग पिछले कुछ वर्षों में और प्रगाढ़ हुआ। हमारा द्विपक्षीय व्यापार और निवेश लगातार बढ़ रहा है। हमें हमारे बीच मजबूत रक्षा सहयोग है। फिनटेक और स्किल डेवलपमेंट हमारी साझेदारी के महत्वपूर्ण घटक बनकर उभरे हैं। हमारे बीच सांस्कृतिक और शैक्षिक संबंध मजबूत हैं और लोगों के बीच काफ़ी आदान प्रदान होता है। बहुपक्षीय मंचों पर भी हमारा सहयोग लगातार बढ़ रहा है। सिंगापुर राष्ट्रपतेः थर्मन षण्मुगरत्नम् इत्यसौ तावत् विगतेषु कतिपयवर्षेषु भारतेन कृतायाः प्रगतेः प्रशंसनम् अकरोत्। भारतीयान्तरिक्षानुसन्धानसङ्घटनेन तावत् पुनरपि ऐतिहासिकः पदक्षेपः विहितः अस्ति। सङ्घटनस्य एतस्य स्पैडेक्स मिशन इत्येतेन अन्तरिक्षयानद्वयगतं संयोजनं वियोजनं च अधिकृत्य ऐतिहासिकं विशेषसाफल्यमधिगतम्। एवं वस्तुतः भारतं, रशिया, संयुक्तराज्य अमेरिका, चीन इत्येतेषां देशानाम् अनन्तरं विश्वस्मिन् चतुर्थः तादृशः देशः जातः यैः अन्तरिक्षे डॉकिंग इति अन्तरिक्षयानगत संयोजन वियोजन प्रविधौ अधिकारः अर्जितः अस्ति। ध्यातव्यमस्ति यत् स्पेस डॉकिंग एक्सपेरिमेंट इत्येतद् अभियानम् इसरो इत्येतस्य सङ्घटनस्य अल्पव्ययसमन्वितं प्रविध्यभियानमस्ति। एतस्य उद्देश्यं PSLV इति प्रक्षेप्यास्त्रस्य साहाय्येन अन्तरिक्षवर्तिनः यानद्वयस्य संयोजनं वियोजनं च अस्ति। एष प्रविधिः भारतभविष्यार्थं विशिष्टः सिद्ध्येत् इति सबलमनुमीयते। स्पैडेक्स मिशन इत्येतस्य अन्तरिक्षयानद्वयगतं संयोजनं वियोजनं च अधिकृत्य सफलतावाप्तेः भारतीयान्तरिक्षानुसन्धानसङ्घटनस्य पूर्ववैज्ञानिकः पद्मभूषणसम्मानालङ्कृतः च नम्बीनारायणन् इत्यसौ प्रसन्नतां प्रकटितवान्। तेन उक्तं यत् विशेषप्रविधिः एषः भविष्यवर्तिनाम् अनेकाभियानानां विशेषतः गगनाभियानस्य सफलतायै अत्यन्तं सहायकः सेत्स्यति इति। भारतीय जनता पार्टी इति दलेन दिल्लीवर्तिभ्यः 5 जनपदेभ्यः प्रभारिणः नियुक्ताः सन्ति। नियुक्तेषु एतेषु भूपेन्द्र गोठवालः केशवपुरं जनपदस्य, विनोद बछेती इत्यसौ नवदिल्ली जनपदस्य, विजय सोलंकी इत्येषः उत्तरपश्चिमजनपदस्य, संजीव शर्मा पश्चिमदिल्ली जनपदस्य अथ राजकुमारः फलवारियाः नजफगढ़ जनपदस्य निर्वाचनप्रभारित्वेन नियुक्ताः सन्ति। भाजपा इत्येतेन दलेन नियुक्तेषु एतेषु सर्वेषु नेतृषु दलस्य विजयार्थं दायित्वम् अस्ति। अथ महाकुंभ संबद्धा वार्ता। महाकुंभ संबद्धस्य अमृत स्नानादिकस्य भव्यं दिव्यं च दृश्यम् इतोपि रम्यं विधातुम् उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः समग्रं प्रयासं करोति। एतस्यामेव दिशि उदग्रयानैः भक्तेषु पुष्पवृष्टिम् अपि असौ तत्र कारितवान्। सर्वेषु घट्टेषु सन्न्यस्तानां च विश्रमस्थलेषु अपि स्नानादि सम्पादनावधौ भक्तानाम् उपरि भव्यतया पुष्पवृष्टिः सर्वैः सानन्दं साक्षात्कृता। उदग्रयानेभ्यः पाटलादिपुष्पाणां वृष्टिं साक्षात् कुर्वद्भिः तटे उपस्थितैः भक्तैः तैः तु ततः सानन्दं सोत्साहं सभक्ति च जय श्रीराम हर हर महादेव इत्येवम् उच्चैः अनारतं घोषः अपि विहितः, येन महाकुम्भस्य महत्त्वातिशयः पौनः पुण्येन सर्वसमक्षम् आयातः। महाकुंभक्षेत्रं स्वच्छतरं विधातुम् उत्तरप्रदेशप्रशासनं विशेषप्रयत्नान् करोति।
स्थानीयं प्रशासनं तावत् एतदर्थम् अनारतं लग्नमस्ति। महाकुम्भमेलकक्षेत्रे सार्धैकसहस्रसङ्ख्याकाः स्वच्छताकर्मिणः, 2,500 च गङ्गासेवादूताः अपि सर्वथा सन्नद्धाः। एवं महाकुम्भं स्वच्छं, सुरक्षितं, सुव्यवस्थितं च विधाय ते स्वच्छताकर्मिणः प्रयागराजीयं क्षेत्रं सर्वतः शुचिमयं कुर्वन्ति इति स्पष्टतः प्रतिभाति। अपरत्र देश-विदेशेभ्यः श्रद्धालवः दिव्य-भव्य-महाकुम्भे सहभागं कर्तुं प्राप्नुवन्तः सन्ति। तत्र च श्रद्धालूनां भोजनस्य अपि विशेषव्यवस्था कल्पिता अस्ति। महाकुम्भे इस्कॉन संस्थया भोजनालयद्वयं निर्मितमस्ति। एतयोः भोजनालययोः प्रतिदिनं प्रायः 1,50,000 जनानां भोजनं निर्मीयमाणमस्ति। इस्कॉन संस्थायाः एतयोः निर्मीयमाणं भोजनमपि विशिष्टं प्रसादरूपम् अस्ति। पाकस्य अनन्तरं भगवते समर्प्य एतस्य महाप्रसादस्य निःशुल्करूपेण लक्षाधिकेभ्यः श्रद्धालुभ्यः वितरणं क्रियते। एषः महाप्रसादः महाकुम्भक्षेत्रे अनेकेषु प्रमुखस्थानेषु वितीर्यते। इस्कॉन संस्थायाः एतयोः भोजनालययोः सहयोगार्थम् अदानी समूहः अग्रणी भूमिकां निभालयति इति ध्यातव्यम्। संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिः जो बाइडेन् इत्यसौ क्यूबा देशम् आलक्ष्य कल्पितान् प्रतिबन्धान् न्यूनीकर्तुं स्वविचारं प्रकटितवान्। ट्रम्प इत्येतस्य कार्यभारग्रहणात् पूर्वमेव बाइडेन् इत्यसौ आतङ्कवादस्य प्रायोजकदेशानां सूचीतः क्यूबा देशं निष्कासयिष्यति इति स्पष्टम्। तावत् प्रतिबन्धानां हि प्राक्तनानाम् अपाकरणपरस्य संयुक्तराज्यामेरिकीयस्य निर्णयस्य प्रशंसा क्यूबा प्रशासनपक्षतः कृता अस्ति। संयुक्तराज्यामेरिकीयं प्रशासनं नूनमेव भविष्ये एतस्य निर्णयस्य विपर्ययमपि साधयितुं शक्नोति इत्यपि जो बाइडेन् इत्यसौ उदघोषयत्। इंडिया ओपन बैडमिंटन इत्याख्य प्रतियोगितायां PV सिन्धु किरण जॉर्ज इत्येतयोः प्रागुपान्त्यचक्रीया स्पर्धा अद्य क्रीड्येत। सात्विक चिराग युगलमपि तावत् एतस्यां प्रतियोगितायां प्रागुपान्त्यचक्रीयां स्वीयां क्रीडेत्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।